श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती। धीनामवित्र्यवतु आनो दिवो बृहतः पर्वतादासरस्वती गजतागन्तु जज्ञम्। हवा चरणं पवित्रं विततं पुराणम्। येन भूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन भूताः। अतिपाप्मानमरातिन्दरेम। ॐ भद्रं कर्णेभिः शृणुयामदेवाः। भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः। स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः। स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ लं नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यम्। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात्। अतमा शिवं बभूवते धनुः। शिवा च नव्याजातमतजानो रुद्रमृडजा। याते रुद्रशिवा तनूरघोरा पापकाशिनी। तगानस्तनुभाषं तमजा गिरिशं ताभिचाकशीः। यामिषुङ्गिरिशन्तहस्ते बिभर्षस्तवे। शिवाङ्गिरित्रतां कुरु माहि पुंसेः पुरुषं जगते। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वविज्जगदजक्ष्मदुं सुमना असते। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषके। अहीगश्च सर्वान् जम्भजन् सर्वाश्च जातु धान्यः। असौ यस्ताम्रोपा अवदत्यधनुस्त्वगं सहस्राक्षशते शुधे। निषेव्य शल्यानां मुखाचिवो नः सुमना भव। गृह्यन् धनुष्कपर्दिनो विशल्यो बाणवागम् उत। अनेशन्नस्येषव आभुरस्य निषङ्गतिः। याते हेतिर्मीढुष्टमहस्ते बभूवते धनुः। तगास्मान् विश्वतस्त्वमजक्ष्मजापरिभुजा। नमस्ते अस्त्वाजुधागानातताज धृष्णवे। उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथोज इषुधिस्तवारे अस्मन्निधेहितम्। शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाहवे सेनान्य
दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पतये नमो नमः सस्मिञ्जगायत्विषीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्दानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विदे क्षेत्राणां पतये नमो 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 भुवन्तरे वारिवस्कृतायौषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानागनिव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरारारण्यानां पतये नमो नमः श्रिकाविभ्यो जिघागुंसभ्यो मुष्णतां पतये नमो नमोऽधिपद्भ्यो नक्तञ्चरभ्यः प्रघ्रन्तानां पतये नमो नम उष्णीचिने गिरिचराज कुरुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आगच्छद्भ्यो विधृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यः शजानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगनाभ्यस्त्रगंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो प्रातेभ्यो प्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टे च वो नमो नमो मृगयुभ्यः स्वदिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नम आशवे चाजिगाय च नमः शीघ्रिगाय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापगजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिसर्गाय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च
प्रतिश्रवाग च नम आशुषेणाग चाशुरथाग च नमः शूराग चावभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुताग च श्रुतसेनाग च नमो द्वन्द्वुभ्याग च हनन्याग च नमो च नमः सूत्याग च सरस्याग च नमो नात्याग च वैशन्ताग च नमः स्तूत्याग च वट्याग च नमो वर्ष्याग च वर्ष्याग च नमो मेघ्याग च विद्युत्याग च नम ईध्रियाग च तप्याग च नमो वात्याग च रेष्मियाग च नमो वास्तव्याग च वास्तुपाग च नमः सोमाग च रुद्राग च नमस्ताम्राग च रुणाग च नमः शङ्गाग च पशुपतगे च नम उग्राग च भीमाग च नमो अग्रे वधाग च दूरे वधाग च नमो हन्त्रे च हनीरसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराग नमः शम्भवे च मयोभवे च नमः शङ्कराग च मयस्कराग च नमः शिवाग च शिवतराग च नमस्तीर्थ्याग च कूल्याग च नमः पार्याग च वार्याग च नमः प्रतरणाय चोत्तरणाग च नम आतार्याग च लाद्याग च नमः षष्ट्याग च फेन्याग च नमः सिकत्याग च प्रभाष्याग च नम इरिण्याग च प्रबध्याग च नमः शिलाग च क्षगणाग च नमः कपर्दिने च पुनस्तगे च नमो गोष्ठ्याग च गृह्याग च नमस्तल्प्याग च गेह्याग च नमः काट्याग च गह्वरेष्ठाग च नमो हृदयाग च निवेश्याग च नमः पागुंसव्याग च रजस्याग च नमः शुष्क्याग च हरित्याग च नमो लोप्याय चोलप्याग च नम ऊर्व्याग च सोर्म्याग च नमः पर्ण्याग च पर्णशद्याग च नमोपगुरमाणाय चाभिघ्नते च नम आक्षिदते च प्रक्षिदते च नमो वह्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पदे दरिद्रन्नीललोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माभेर्मा रोमो तेषाम् किञ्चनामवते या ते रुद्रशिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागम् रुद्राय तपसे कपर्दिने क्षगद्वीराय प्रभरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोदनो मयस्कृधिः क्षगद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुरागजे पिता तदस्यामतव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकम् मानमुक्षन्तमुतमान उक्षितम् मानो वधीः पितरम् मोतमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनजे मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो बधिर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षगद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यधा च नः शर्म गच्छद्विबर्हाः स्तुहि श्रुतम् गर्तसदं युवानम् मृगन्न भीममुपहत्नुमुग्रम्
मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामरवध्यस्तनुष्वपीद्धस्तोकाजतनजाजमृडज मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधम् निधानकृत्यम् वसान आचरपिनाकम् बिभ्रदागहि विकिरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगृह्हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पदाचीनामुखाकृधि सहस्राणि सहस्रशोरे रुद्रा